श्रीगुरुभ्यो नमः। नमः सर्वेभ्यः। या देवी स्तूयते नित्यं विदधीर्वेदपारदेः सा मे वस्तु जिह्वाग्रे ब्रह्मरूपा सरस्वती। रूपादिचतुष्टयं पृथिव्यां पाकजम् अनित्यं च अन्यत्र अपाकजं नित्यम् अनित्यं च नित्यगतं नित्यम् अनित्यगतम् अनित्यम् इति अन्नम्भट्टैः ग्रन्थैः उक्तम्। अस्माभिः पठितमेव अस्ति। अत्र रूपरसगन्धस्पर्शानां साधारण आकारान् आह ग्रन्थकारः कथं भवति इति। द्रव्यवृत्तिः नवद्रव्याणि अस्माभिः दृष्टा। पृथिवी तेजो वायुवाकाशकालविधात्मं मनसि। आकाशादिकं तु विभुपदार्थाः नित्यरूपेण एव वर्तन्ते। तत्र नित्य अनित्यभेदेन वर्तमानाः पृथिव्यादिचतुष्टयं पृथिवी अप् तेजः वायुः। तेषां परमाणुगतं नित्यत्वरूपेण कार्यरूपम् अनित्यत्वरूपेण वर्तते। कार्यरूपम् अनित्यत्वरूपेण इत्युक्ते द्वणकादारभ्य सर्वमपि अनित्यत्वरूपेण वर्तते। अत्र किम् उक्तम् अन्नम्भट्टैः रूपादिचतुष्टयम्। रूपादिचतुष्टयम् इत्युक्ते गुणानामपि अस्माकं गुणानां संख्या अपि अस्माकं विदितमेव। इति 24 गुणाः इति अस्माभिः पठितमेव अस्ति खलु रूपरसगन्धस्पर्श। अत्र रूपादिचतुष्टयम् इत्युक्ते रूपरसगन्धस्पर्श स्पर्शाः रूपादिचतुष्टयरूपेण व्यवह्रियन्ते। रूपादिचतुष्टयं पृथिव्यां पाकजम् अनित्यं च इति वयम् इदानीं पृथिवी अप् तेजः वायुः नित्यानित्यरूपेण स्थिताः ये वर्तन्ते द्रव्येषु तेषामेव इदानीं वयं चिन्तयामः। रूपादितेषु रूपादिचतुष्टयं कथं वर्तते इत्युक्ते रूपादिचतुष्टयं पृथिव्यामेव पाकजम् अनित्यं च। पाकजम् इत्युक्ते किं भवति? पाकः इत्युक्ते अत्रापि पचनक्रिया यावदेव भवति, किन्तु पाकः इत्युक्ते तेजस्संयोगः। तेजस्संयोगेन सूर्यरश्मिना अथवा अग्नौ अथवा वायुना अपि कदाचित् एवं शैत्येन वा उष्णेन वा रूपस्य वा रसस्य वा गन्धस्य वा स्पर्शस्य वा परिमाणः भवत्येव। पाकजम् इत्युक्ते तेजस्संयोगः। पृथिव्यां परमाणुः अपि वर्तते नित्यरूप। पृथिवी सा च द्विविधा नित्या अनित्या च नित्या परमाणुरूप अनित्या कार्यरूप इति पठितमेव अस्ति। अतः पृथिव्यां सर्वत्रापि परमाणुष्वेव पाकः भवति इत्यपि वादः वर्तते। अत्र पृथिव्यां परमाणुषु पाकः भवति। पाकः अन्यत्र वर्तते वा इत्युक्ते न वर्तते, पृथिव्यामेव वर्तते। यदा वयं वदामः यत्र कुत्रापि गच्छामः जलं जलमेव भवति खलु। पृथिवी अप् जलं जलमेव भवति। यदि विदेशे गच्छामः ग्रामे गच्छामः अस्मद् नगरे वर्तयिष्यामः जलं दृष्ट्वा वयं वक्तुं शक्नुमः जलम् इदं जलमिति वक्तुं शक्नुमः एव। तत्र परिणामः न भवति। सर्वत्र जलं जलमेव भवति। किञ्चित् वैलक्षण्यं तु भवति, किन्तु परिणामः नास्ति। वैलक्षण्यं स्वाश्रयसम्बन्धेन रूपे किञ्चित् नीलरूपेण अथवा कृष्णरूपेण एवं भवितुम् अर्हति। स्वाश्रयत्वेन कुत्र आश्रयित्वा वर्तते इति कारणात्। किन्तु जलं जलमेव भवति, तत्र तु न परिवर्तनं वर्तते। तदेव यत्र कुत्रापि गच्छामः तेजसि परिवर्तनं वर्तते एव इत्युक्ते नास्ति। यत्र कुत्रापि गच्छामः अग्निं दृष्ट्वा अग्निः इति वदामः वयं, तथैव सूर्यं दृष्ट्वा सूर्यः इति वदामः। यत्र कुत्रापि या इङ्ग्लान्द् गच्छन्तु या अमेरिका गच्छन्तु या अस्माकं देशे एव वर्तते, किन्तु सूर्यः एव, तेजः एव, अग्निः एव खलु। तत्र परिवर्तनम् अस्माभिः न दृष्टं। तदेव वायुः यत्र कुत्रापि गच्छामः स्पर्शम् अनुभूत्वा वयं वदामः वायुः वाति इति। तत्र किञ्चित् परिवर्तनं वर्तते वा? न वर्तते। किन्तु पृथिव्यां तु एवं नास्ति। पृथिव्यां
एकत्र घटरूपेण भासते, अन्यत्र पटरूपेण, अन्यत्र मठरूपेण, अन्यत्र काश्मीरफलरूपत्वेन, अन्यत्र अस्मदादीनां शरीररूपेण, अन्यत्र मृगरूपेण, अन्यत्र पक्षिरूपेण, अन्यत्र पर्वतरूपेण इति वैलक्षण्यं वैविध्यता विविधता तत्र वर्तते। यदि पृथिवी परमाणुषु अपि पाकः भवति, पृथिवी जेणुकादिषु अपि पाकः वर्तते इति नैयायिकमतः। यदि अन्यत् केषाञ्चित् मते तु परमाणुष्वेव पाकः इत्यपि अस्ति, नैयायिकमते तु तद् नास्ति। यदि पाकस्य यदा वैविध्यं पृथिव्याम् एवं कथं भवति इत्युक्ते पृथिवी परमाणुषु यः पाकः भवति तेन उत्पद्यते वैविध्यं। पाकजं पाकः इत्युक्ते तेजस्संयोगः इति अस्माभिः दृष्टमेव। तदा पृथिव्याम् अनेकरूपाणि दृश्यन्ते। सर्वमपि पृथिवी अस्मदादीनां शरीरवत् पृथिवी एव वर्तते। पर्वते अपि पृथिवी एव, पर्वतमपि पृथिवीरूपा एव वर्तते। यदा वृक्षः अपि, मर्कटः अपि, गरुडः अपि पश्यामः, सर्वं पृथ्वीरूपेणैव वर्तते तत्र। अतः तत्र वैविध्यं वर्तते पाकः। परमाणुषु पाकेन एव एतानि रूपाणि दृश्यन्ते इति वक्तुं शक्नुमः। किन्तु परमाणुषु यः पाकः भवति तेन च पाकजं किं भवति, एवं रूपपरिवर्तनमादिकं। यदि रूप रस गंध स्पर्शे तेजस्संयोगः पाकः इत्युक्ते स एव पाकः सर्वत्र वर्तते एव। या विलक्षणः इत्युक्ते विलक्षणः। अत एव विजातीय तेजस्संयोगः इत्युक्ते। विजातीय इत्युक्ते वैलक्षण्येन वर्तते, विलक्षण तेजस्संयोगः। यदा किञ्चित् चिन्तयामः अस्मिन् विषये, एकम् आम्रफलं श्वेतफलम् अस्ति, अपक्वफलम् अस्ति, तस्य रूपम् अस्माभिः दृष्टं हरितवर्णम् अस्ति। तस्य स्पर्शेन कठिनत्वं ज्ञायते। तत्र रसम् आम्लत्वरूपेण वर्तते, तत्र गन्धमपि किञ्चित् अन्यत् गन्धं भवति। तथैव सुगन्धः अपि भवति, पक्वफले अपक्वफले गन्धस्य परिवर्तनं वर्तते अस्माभिः। तदपि प्रतिदिनं दृष्टमेव भवति अत्र। अतः यदि एकः एव तेजस्संयोगः वा, किमर्थम् एकः संयोगः इति न वर्तते उच्यते इत्युक्ते, यदि आम्रफलम् अस्ति, अपक्व आम्रम् अस्ति, तत् तृणपुञ्जे निक्षिपामः पक्वात्। अन्य दिनद्वयानन्तरं पश्यामः, दिनत्रयानन्तरं पश्यामः, तस्य हरितवर्णस्य परिणामेन पीतरूपं तत्र दृश्यते, पीतरूपमेव दृश्यते, हरितवर्णं नास्ति तत्र तेजस्संयोगः कारणम् इति वदामः। तृणपुञ्जे यः तेजस्संयोगः वर्तते तेन हरितरूपं नश्यति, पुनः नूतनरूपं पीतवर्णम् उत्पद्यते इति वक्तुं शक्यते अस्माभिः। स एव तेजस्संयोगः यदि रसे गन्धे स्पर्शे अपि वर्तते चेत्, यदा हरितवर्णः पीतवर्णः जातः, तदा एव आम्लरसमपि किञ्चित् परिवर्तनं भवितुम् अर्हति। तदेव तेजस्संयोगः अस्ति चेत्। किन्तु केचित् पीतवर्ण आम्रफलेष्वपि दृष्टम् अस्माभिः, मधुररसं न वर्तते, स एव पुरातन आम्लरसमेव वर्तते इत्युक्ते रसे तत्र परिवर्तनं नाभूत् तावत्पर्यन्तम्। अतः यदा रूपस्य परिवर्तनम् आसीत्, तत्र रसस्य परिवर्तनं नाभूत् एवम्। यदि रसस्यापि परिवर्तनं स्यात्, तत्र रूपस्यापि परिवर्तनं स्यात्, तदा तत्र गन्धस्य किञ्चित् परिवर्तनम् अभूत् वा इत्युक्ते पीतवर्ण रस परिवर्तन आम्रफलेपि कदाचित् दुर्गन्धः भवितुम् अर्हति, यतः सः अतीव पक्वः फलः। तदनन्तरं तस्य नाशवशात्
दुर्गन्धः सुगन्धस्य नाशः सः दुर्गन्धः किमर्थम् इत्युक्ते तत्र अन्यत् तेजस्संयोगः यत्र रूपपरिवर्तनम् आसीत् तत्र अन्यत् तेजस्संयोगः अन्यः तेजः संयोगः यत्र रसस्य परिवर्तनम् आसीत् तत्र अन्यः तेजस्संयोगः यत्र गन्धस्य परिवर्तनः तत्र अन्यः संयोगः अत एव हरितफलेषु हरित आम्रेष्वपि कदाचित् मधुररसम् अस्माभिः अनुभूयते हरितफलेषु अपि पीतफलेषु अपि आम्लरसम् अनुभूयते रसस्य परिवर्तनम् एकदा एव रूपेण सह न भवति यतः विलक्षणतेजस्संयोगः विजातीयतेजस्संयोगः वर्तते इति कारणात् तदेव स्पर्शे अपि यदा पीत आम्रफलमपि कठिनं भवितुम् अर्हति कदाचित् कदाचित् हरितवर्ण आम्रफलमपि मृदु भवति स्पर्शे अपि तत्र भेदः वर्तते अतः एकसमये एव रूपस्य यत् समये रूपस्य परिवर्तनम् आसीत् तत्समये एव रसस्यापि परिवर्तनम् आसीत् इति वक्तुं न शक्यते अथवा तत्समये एव गन्धस्य परिवर्तनम् आसीत् अपि न वक्तुं शक्यते तत्समये एव स्पर्शस्य परिवर्तनं नास्ति इत्यपि वक्तुं न शक्यते किमर्थं न वक्तुं शक्यते रूपे वर्तमानः तेजस्संयोगः अन्यः रसे वर्तमानः तेजस्संयोगः अन्यः गन्धे वर्तमानः तेजस्संयोगः अन्यः स्पर्शे वर्तमानः तेजस्संयोगः अन्यः इति कारणात् अतः भिन्नभिन्नजातीयाः पाकः एवं भवति गन्धजनकः विजातीयः यदा तद् वयं पश्यामः रूपजनक तेजस्संयोगापेक्षया रसजनकतेजस्संयोगः विजातीयः रसजनकतेजस्संयोग अपेक्षया गन्धजनकतेजस्संयोगः विलक्षणः गन्धजनकतेजस्संयोगापेक्षया विजातीयः स्पर्शजनक तेजस्संयोगः एवं भिन्नभिन्नजातीयाः पाकाः वर्तन्ते एव आम्रादौ यदि ऊष्मलक्षण विजातीय तेजस्संयोगात् आमादौ तत्र वयं एकं घटं स्थापयामः श्यामरूपेण यः घटः अस्ति यदा निर्मितसमये सः ऊष्मलक्षण विजातीय तेजस्संयोगात् पूर्वरहितरूपस्य नाशः पीतवर्णस्य अन्यरूपस्य रक्तवर्णस्य उत्पत्तिः अपि तत्र भवति एवं भवति खलु तदेव तत्र पाकवशात् एवं क्वचित् पूर्वरहितरूपसत्त्वे रूपादिचतुष्टयम् एवं फले तु दृष्टमेव अस्माभिः अस्ति यदा परमाणुषु रूपान्तरस्य उत्पत्तौ द्यणुकौ रक्तरूपं भवति यदा पूर्वतनरूपस्य तेषां मते वैशेषिकाः किं वदन्ति तेषां मतेषु परमाणुषु एव पाकः न तु द्यणुकादिषु पाकः भवति इति तेषां मतः अतः वैशेषिकानां नाम संज्ञा अन्यदस्ति पीरुपाकवादिनः पीरु इत्युक्ते परमाणुषु एव पाकः इति उक्तत्वात् पीरुपाकवादिनः वैशेषिकाः भवन्ति तेषां मध्ये परमाणुषु एव पाकः न तु द्यणुकादिषु यदि आमनिक्षिप्ते घटे पूर्वतनरूपस्य नाशः नीलरूपस्य कृष्णरूपस्य नाशः भवति रूपान्तर उत्पत्तौ श्यामरूपनाशः ते किं वदन्ति परमाणुषु एव भवति इति कथनात् तदनु रक्तवर्णस्य उत्पत्तिः च परमाणुपर्यन्तं श्यामघटस्य नाशः भवति श्यामरूपस्य नाशः भवति परमाणुषु अन्यत् रक्तस्य उत्पत्तिः भवति पुनः द्विणुकादिः उत्पद्यते क्रमेण रक्तरूपघटस्यापि उत्पत्तिः भवति इति वैशेषिकाः वदन्ति तत्र परमाणुः तेषां समवायिकारणं भवति तेजस्संयोगः भवति असमवायिकारणम् अदृष्टादिकं निमित्तरूपं भवति अत्र अदृष्टादिकम् इत्युक्ते चेतनासंयोगः यदा अस्मदादीनां तत्र पुरुषादीनां व्यक्तिना किं क्रियते तदपि निमित्तकारणेन स्वीकर्तुं शक्यते एव रूपान्तरस्य उत्पत्तौ द्यणुके रक्तरूपं समवायिकारणं
परमाणुषु विद्यमानस्य रक्तरूपत्वम् असमवायकारणं भवति। अवयविगतरूपं प्रति अवयवगतरूपम् असमवायकारणम् इति तन्तुषु विद्यमानं रूपं पटस्य असमवायकारणम्। परमाणुषु रूपं प्रति विजातीय संयोगः पाकः असमवायकारणं भवति। द्व्यणुकादिरूपे द्व्यणुकं समवायकारणं भवति। कारणरूपं तत् अपि एवमेव तेषां पीरुपाकवादिनः वदन्ति। नैयायिकाः किं वदन्ति, परमाणुपर्यन्तेषु अवयविनि अवयवेषु च, न केवलम् अवयविनि अवयवेषु च पूर्वतनस्य नाशं तत्र युगपद् रूपान्तरस्य उत्पत्तिः भवति इति तेषां मते उक्तम्। अवयविव्याप्त अवयवेषु परमाणुषु युगपदेव पाकवशात् परावृत्तिः भवति। अत एव नैयायिकानां मते अवयवि इत्युक्ते पिठरम् इति वदन्ति। पिठरम् इत्यस्य अवयवि इत्यर्थः। अतः नैयायिकानां नाम आसीत् पिठरपाकवादिनः। यतः अवयविपर्यन्तं गच्छन्ति, अवयविनि अवयवेषु च पूर्वतरस्य रूपं नश्यति, युगपदेव रूपान्तरस्य उत्पत्तिः भवति, पाकवशात् युगपदेव परावृत्तिः तत्र सम्भवति इति नैयायिकानां वादः। अत एव पार्थिवपरमाणुरूपादिकम् अनित्यम् इत्यर्थः। पार्थिवपरमाणुषु यद्यपि परमाणुः नित्यः, परमाणुषु पाकजं रूपं रसं गन्धं स्पर्शं किमपि तत्र अनित्यम् इत्युक्तम्। अन्यत्र पाकजं नित्यम् अनित्यं च। अन्यत्र अपाकजम्, अन्यत्र इत्युक्ते अस्माभिः पृथिव्या चतुष्टयमेव स्वीकृतमेव खलु। अप् तेजः वायुः, तेषु अपाकजम् एव, तेषु पाकः न भवति। अतः तेषु जलो तेजवायुषु पाकः ये गुणाः यदा योग्यं सम्भवन्ति तत्र पाकः न भवति इति कारणात् किं भवति, नित्यगतं नित्यं भवति, नित्यं नित्यमेव भवति। नित्यम् इत्युक्ते परमाणुषु नित्यत्वं वर्तते। जणकादिपर्यन्तं, जणकादारभ्य तत्र अनित्यरूपं वर्तते एवम्। अन्यत्र अपाकजं नित्यम् अनित्यं, जलतेजवायुषु पाकः नास्ति इति कारणात् नित्यं नित्यमेव वर्तते, अनित्यम् अनित्यमेव वर्तते। पृथिव्यामेव परमाणुषु जणकादिषु अपि नैयायिकमते तत्र परावृत्तिः भवति। द्वयमपि अनित्यमेव भवति, पाकजेन उत्पन्ना तत्र अनित्याः एव वर्तन्ते। अत्र ये गुणाः यदा योग्यं कुत्र भवन्ति, अन्यत्र इत्युक्ते अप् तेजो वायुः। यदि रूपादिचतुष्टयम् उद्भूतं भवति चेदेव अस्माकं दृष्टिपदे आगच्छति। उद्भूतरूपत्वं नास्ति इति चेत् प्रत्यक्षं कदापि न भवति। त्रिणकादिषु आरभ्य एव अस्माभिः द्रष्टुं शक्यते, तदेव उद्भूतरूपम् इत्युक्तम्। अनुद्भूतरूपत्वम् अप्रत्यक्षमेव सिद्ध्यति, तत्र अस्माभिः द्रष्टुं न शक्यते। उद्भूतं नाम प्रत्यक्षप्रयोजकः धर्मः, तदभावः अनुद्भूतः इत्युक्तम्। अत एव किमुक्तं, रूपादिचतुष्टयं पृथिव्यां पाकजम् अनित्यं च, अन्यत्र अपाकजं नित्यम् अनित्यं च। नित्यगतं नित्यं यत्र नित्यम् अस्ति परमाणुषु तत्र नित्यमेव वर्तते, यत्र गणकादारभ्य अनित्यं वर्तते सः अनित्यः एव। पाकः अवयविनी सर्वत्र युगपदेव भवति वा परमाणुष्वेव भवति वा इति सन्देहे, परमाणुष्वेव भवति इति वैशेषिकानां मतं, न अवयविनी अपि भवति इति नैयायिकानां मतं। विविधं वर्तते। नमो नमः, धन्यवादाः।